वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां स्वागतं सुस्वागतं च विहरामि। अहं किशोरचंद्र पाढ़ी। लघुशब्देन्दुशेखर ग्रंथस्य कारक प्रकरणं समाश्रित्य चर्चा करिष्यते। इदं त्रयोदशपत्रम्। अधुना अभिहिते तु प्रथमा इति वार्तिकं समाश्रित्य चर्चा उपस्थाप्यते। आदौ पाठस्य मुख्यांशाः उपस्थाप्यन्ते। अभिधानं च प्रायेण तिङ्कृत् तदित समासैः परिगणनानाम् उदाहरणानि नागेशेन परिगणन प्रत्याख्यान प्रकारः भाष्यमत विवेचनं स्वर्गीध्वस्तः इति वाक्यस्य तात्पर्यं निपातेन कर्मत्वशक्तेः अनुक्तत्वम्। आदौ उपक्रमः। पाणिनीय व्याकरणे अनविहिते इति एकं सूत्रं वर्तते। एतत्तु अधिकार सूत्रम्। कर्मणि द्वितीया इत्यादिषु सूत्रेषु अनविहिते इति अधिकारस्य उपस्थितिर्भवति। अतः अनुक्ते कर्मणि द्वितीया इति सूत्रार्थः सम्पद्यते। एवञ्च अभिहिते कर्मणि का विभक्तिर्भवति इति जिज्ञासायाम् अभिहिते प्रथमा इति वार्तिकं प्रणीतं कात्यायनेन। अभिहिते तु कर्मणि प्रातिपदिकार्थमात्रे इति प्रथमा इति सिद्धान्तकौमुद्यां लिखितेन उक्तम्। अस्य अयम् आशयो यत् पंचकं प्रातिपदिकार्थ इति पक्षे कारकम् अपि प्रातिपदिकार्थ अन्येन प्रत्ययेन अभिहिते केवलं स्वार्थम अवशिष्यते। अतः अभिहिते कर्मणि प्रथमा अभिहिते कर्तरि प्रथमा एवं सर्वत्र अर्थः करणीयः। अस्य वार्तिकस्य अर्थः नागेशेन इत्थं प्रदर्शितः। तत्प्रातिपदिकार्थगत कारकशक्तौ अन्येन अभिहितायां स्वर्थे प्रातिपदिकात् प्रथमा इति। अर्थात रामः गच्छति इति वाक्ये राम प्रातिपदिकार्थगत कर्तृकारकत्वं तिङ् प्रत्यय द्वारा अभिहिते स्वर्थे प्रातिपदिकार्थे प्रथमा भवति इति अर्थः। केन अभिधानम् इति प्रश्ने अभिधानं च प्रायेण तिङ्क्रोत् तदित समासैः इति उक्तम्। तिङ्गः उदाहरणं हरिः सेव्यते इति। अत्र कर्तृवाचकं पदम् अध्याहार्यम्। अर्थात देवदत्तेन हरिः सेव्यते इति। सेवधातुः लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रेण कर्मणि अर्थे लकारो विहितः। कर्मणि लकारे यक् प्रत्यये भावकर्मणोः इति आत्मने पदे सेव्यते इति रूपम्। अत्र कर्म तिङ् प्रत्ययेन उक्तं भवति। अतः धातु प्रकृतिक आख्यातेन तिङ्गा कर्मणः उक्तत्वेन हरिशब्दात् प्रथमा विभक्तिः न तु द्वितीया। कर्तुः अनुक्तत्वात् अनुक्ते कर्तरि तृतीया इति देवदत्तपदात् तृतीया विभक्तिः भवति। कृतः उदाहरणं लक्ष्म्या सेवितो हरिः। अत्र सेवधातुः तयोरेव कृत्यक्तक्लर्थः इति सूत्रेण कर्मणि अर्थे अक्तप्रत्यये सेवितः इति रूपं निष्पन्नम्। अत्र वाक्ये कर्तृपदं लक्ष्मीः कर्म च हरेः
धातुतरनिष्ठक्तप्रत्ययेन कर्मणः अभिहितत्वात् हरिः इत्यत्र प्रथमा विधीयते। कर्तुः अनुक्तत्वात् लक्ष्मीपदात् तृतीया सिद्ध्यति। तद्धितस्य उदाहरणं तस्मै प्रातिपदिकाय प्रयोगाय वा हितः तद्धितः। प्रातिपदिकात् प्रयोगसाधकः प्रत्ययः तद्धितः। अस्य उदाहरणं शतेन कृतः अश्वः सत्यः। शतशब्दात् तेन कृतम् इति विग्रहे यत् प्रत्यये सत्यः इति रूपं सिद्धं भवति। अत्र क्रयणरूपफलाश्रयः भवति अश्वः, अतएव अश्वः कर्म। तद्धितेन यत् प्रत्ययेन अश्वरूपकर्मणः उक्तत्वेन अश्वपदात् प्रथमा भवति। समासस्य उदाहरणं भवति प्राप्तानन्दः। प्राप्तः आनन्दो यं स प्राप्तानन्दः। अनेकमन्यपदार्थे इति सूत्रेण बहुव्रीहि समास। प्राप्तिरित्यत्र गत्यर्थकर्मक इति सूत्रेण कर्तर्यक्तप्रत्ययः। आनन्दः कर्ता फलाश्रयरूपकर्मत्वस्य अन्यपदार्थत्वात् प्राप्तानन्दपदं कर्म भवति। समासेन कर्मणः उक्तत्वात् प्राप्तानन्दः इति प्रथमा विभक्तिः। क्वचित् निपातेन अभिधानं भवति इति सिद्धान्तकौमुद्यां लिखितमस्ति। अस्य अयम् आशयः। सिद्धान्तकौमुद्यां वृत्तौ अभिधानं च प्रायेण तिङ् कृत् तद्धितसमासैः उक्तम्। अत्र वाक्ये प्रायेण इति पदस्य प्रयोगः कृतः। प्रायेण पदप्रयोगस्य प्रयोजनं भवति क्वचित् निपातेन अभिधानम् इति। अस्य उदाहरणं विषवृक्षोऽपि संवर्ध्य स्वयं छेतुम् असाम्प्रतं। साम्प्रतं नाम युज्यते इति अर्थः। न साम्प्रतम् असाम्प्रतं न युज्यते इति अर्थः। अनुचितम् इति। अत्र संवर्धन क्रियायाः कर्म भवति विषवृक्षः इति। विषवृक्षं संवर्ध्य इति अर्थः। परन्तु अपिनानिपातेन विषवृक्षरूपकर्मत्वस्य अभिधानात् विषवृक्षशब्दात् कर्मणि द्वितीया न भवति, परन्तु उक्ते कर्मणि प्रथमा इति। तत्र विषवृक्षो शब्दे प्रथमा विभक्तिः। परिगणन विषये नागेशस्य किम् अभिमतम् इत्यस्मिन् विषये चर्चा उपस्थाप्यते। नागेशमते अनभिहिते इति सूत्रं न करणीयम्, परिगणनमपि नावश्यकम्। अर्थात् अभिधानं च प्रायेण तिङ् कृत् तदितसमासैः इति यत् परिगणनं लिखितेन कृतं तन्न समीचीनम् इति नागेशस्य अभिप्रायः। एवं च परिगणनस्य यानि उदाहरणानि नागेश लिखितेन प्रदत्तानि तानि सर्वाणि उदाहरणानि नागेशेन प्रत्याख्यातानि। परिगणन अस्वीकारे दोषः। परिगणनस्य अस्वीकारे कटं भीष्मं कुरु इति वाक्ये भीष्म प्रातिपदिकात् द्वितीया विभक्तिः न स्यात् इति शंका उदेति। यतः कटं भीष्मं कुरु इत्यादौ विशेष्यात् उत्पन्न द्वितीयायाः गतार्थत्वेपि विशेषणपदात् भीष्मपदात् द्वितीया विधानाय परिगणनं कर्तव्यम्। यद्यपि कटोत्तर द्वितीयया
भीष्मगत कर्मत्व शक्ति उक्ता भवति तथापि परिगणनातेव विशेषणवाचकात् भीष्मपदात् द्वितीया भवति। अत्र समाधानम् उपस्थाप्यते। प्रक्रियादशायां कटोपि कर्म भीष्मादयोपि कर्म भीष्मं कटं कुरु इति वाक्ये कटपद अम्बिभक्ति द्वारा कटत्व विशिष्ट कटनिष्ठ कर्मत्वस्य उक्तत्वेपि भीष्मत्वादि गुण विशिष्टस्य कटनिष्ठ कर्मणः बोधनाय भीष्मपदात् द्वितीया भवति। विभक्ति उत्पत्ति उत्तरम कटपद भीष्मपदयोः विशेष्य विशेषण भाव संबंधेन अन्वयो भवत्येव। उक्तं च भाष्ये अशेषत्वात् नत्र शेषलक्षणा षष्ठीति, अर्थात अनन्वितार्थक कर्मादीनाम अभावात् च नन्या न केवला प्रकृति ही प्रयोक्तव्या नापि केवलः प्रत्ययः इति अपदं न प्रयुञ्जीत इति नियमानुरोधेन भीष्मं कटं कुरु इत्यत्र कटपदोत्तर द्वितीयया कर्मणः उक्तत्वेपि द्वितीया भीष्मपदात् भवत्येव। क्रियान्वयित्वं कारकत्वम् इति नियमेन कटकर्मणः भीष्मस्यापि करणक्रियायामन्वयो भवति। तत्र साक्षात् सम्बन्धेन न कारकस्य क्रियया साकम् अन्वयो भवति। भीष्मरूपकर्मणः साक्षात् करणक्रियायामन्वये भीष्म प्रातिपदिकात् द्वितीया भवति। अतः भाष्यकृता परिगणनं प्रत्याख्यातम्। तिङ् परिगणनस्य प्रत्याख्यानं नागेशेन विहितम्। हरिः सेव्यते इति यद् उदाहरणं प्रदर्शितं लिखितेन तत्तु न अस्य फलम्। यतः अनवकाशा प्रथमा बाधिका भविष्यति। उक्तं च भाष्ये अनविहित वचनम् अनर्थकम् प्रथमा विधानस्य अनवकाशत्वात् प्रथमा भविष्यति। विप्रतिषेधेन इति द्वितीयायाः अवकाशः कष्टं करोति कटं करोति इति। प्रथमायाः अवकाशः अकारकं वृक्षः प्लक्ष्यः इति। कृत् परिगणनस्य प्रत्याख्यानमपि नागेशेन विहितम्। लक्ष्म्या सेवितो हरिः इति उदाहरणमपि न अनविहिताधिकारस्य फलम्। यतोहि अनवकाशत्वात् प्रथमा बाधिका भविष्यति अथवा परत्वात् प्रथमा भविष्यति। अतः कृत् परिगणनं नावश्यकम्। तदितस्य यत् उदाहरणं सत्यः ह्रस्वः इति दत्तं तद् उदाहरणम् असङ्गतम्। ग्रामं गच्छति इत्यस्य स्थाने कर्म गच्छति इति प्रयोगः न भवति। यतः विभक्तिवाच्यतावच्छेदक उद्भूत शक्ति पुरस्कारेण कर्मादिभाषकता सामर्थ्यं कर्मादिपदानां नास्ति। एवं च तदितादेहिरपि द्वितीया विभक्तेः प्राप्तिरेव नास्ति। अतः उदाहरणमिदं न समीचीनम् इति नागेशेन प्रतिपादितं शेखरे। औपगवः चित्रगुः इति तदितस्य उदाहरणं भवितुम् अर्हति। वस्तुतः सत्यः अश्वः इत्यस्य स्थाने औपगवः चित्रगुः इति प्रत्युदाहर्तुं युक्तम्। उपगोः अपत्यमिति विग्रहे तस्यापत्यमिति सूत्रेण अण् प्रत्यये
औपगवः इति पदं निष्पन्नम्। अत्र उपगूपद घटकस्य ङस् प्रत्ययस्य जन्यजनक भाव संबंधो अर्थः उपगु संबंधवान अपत्यः इति अर्थ। उपगु ङस् इत्यस्मात् अण प्रत्यय तद्धितेन अण प्रत्ययेन संबंधार्थः उक्तो भवति। अत्र संबंधस्य षष्टिवाच्यत्वेन प्राप्त षष्टिवरणाय अनविहिते इति सूत्रम् आवश्यकम्। तत्र उपगु निरूपित जन्यजनक भाव रूपस्य संबंधस्य तद्धितेन उक्तत्वात् न षष्टि। एवं च चित्रा गावो यस्य इति विग्रहे चित्राजस् गोजस् इति अलौकिक विग्रहे अनेकमन्य पदार्थ इति सूत्रेण बहुव्रीहि समासो भवति। अत्र समासेन स्वस्वामी भाव रूप संबंधः उक्तो भवति। अतः चित्र गोस्वामित्व अर्थात् चित्रगु शब्दात् षष्टि विभक्ति ही न भवति। अनाभिहिताधिकाराभावे औपगवः इत्यत्र दोषाभावः इति शंका। अनाभिहिते इति सूत्रस्य भावे यथा औपगवः चित्रगुः इत्यत्र षष्टि प्राप्नोति तथैव प्रथमापि प्राप्नोति। प्रथमया षष्टि विभक्तेः बाधः स्यात्। अतः अनभिहिताधिकाराभावेपि न कोऽपि दोषः इति शंका आयाति। अत्र समाधानम् उपस्थाप्यते। वस्तुतः घटः पटः इत्यादौ प्रथमान्तस्थले कर्तृत्वार्थस्य प्रतीतिर्भवति, स तु न षष्ट्यर्थः। अतः घटः इत्यत्र षष्ठी अवाच्यत्वेन प्रातिपदिकार्थपदेन ग्रहणं दृश्यते। अर्थात् षष्टिवाच्यत्वेन अदृष्टस्य प्रातिपदिकार्थत्वं भवति। औपगव शब्दबोध्यः संबंधार्थः षष्टिवाच्यत्वेन दृष्टः। अतः औपगव शब्दात् षष्ठिवरणाय अनविहिताधिकारः आवश्यकः। कृते तु अनविहिताधिकारे अभिहितः सुअर्थः अन्तर्भूतः प्रातिपदिकार्थ संपन्नः इति रीत्या प्रथमा भवति। भाष्यमते औपगवः चित्रगुः इति अनयोः अप्रत्युदाहरणत्वं यथा घटशब्दस्य घटत्ववान् घटः अर्थः तथैव औपगवः इत्यस्य उपगु संबंधवान् अपत्यः इति अर्थः स्यात्। एवं च यथा घटत्व प्रवृत्ति निमित्तं तदाश्रयः घट तथा उपगु संबंध प्रवृत्ति निमित्तं तदाश्रयः औपगवः। प्रवृत्ति निमित्तं तदाश्रयश्च प्रातिपदिकार्थः। अतः औपगवः चित्रगुः इत्यादौ प्रातिपदिकर्थत्वात् प्रथमा सिद्ध्यति। एवं च तद्धित परिगणनस्य एतद् उदाहरणं न समीचीनम्। चित्रगुः इति परिगणनस्य उदाहरणं न भवति। अतः अनेकमन्य पदार्थे सूत्रे भाष्ये उक्तं यत् चित्रगु शब्दे षष्ट्यर्थ संबंधस्य नियमेन प्रतीतिर्भवति। अतः षष्टि स्यात् इति आशंक्य अभिहितः सुअर्थ अंतर्भूतः प्रातिपदिकार्थ संपन्नः इति प्रथमा इति समाहितम्। अर्थात् षष्ट्यर्थस्य संबंधस्य प्रवृत्ति निमित्तत्वेन अंतर्भावे प्रातिपदिकार्थपदेन
ग्रहणात् प्रथमा सिद्ध्यति। कारक प्रातिपदिकार्थ व्यतिरिक्त स्वस्वामी भावादि संबंध शेष। अत्र संबंधस्य प्रातिपदिकेन उक्तत्वात् अशेषत्वम् अस्ति। शेषत्व विवक्षायाम एव षष्ठी। तस्मात् संबंधार्थस्य अशेषत्वात् चित्रगु शब्दे षष्ठी न प्राप्नोति। इत्थं सत्यः इत्यत्र विभक्तिवाच्यतावच्छेदकस्य कर्मत्वाभावात् द्वितीया न भवति। औपगवः चित्रगुः इत्यत्र संबंधः प्रातिपदिकार्थः संपन्नः, अतः न षष्ठी। एवं च भीष्मं कटं कुरु इत्यत्र अगत्या द्वितीया भवति। अतः अनभिहिते इति सूत्रस्य किमपि प्रयोजनं नास्ति। तद्धित परिगणन विषये नागेशमतम् उपस्थाप्यते। क्रिया द्विविधा भवति, साध्य क्रिया सिद्ध क्रिया। पचति भवति इत्यादि साध्य क्रिया, यत्र अन्यायाः क्रियायाः आकांक्षा नोदेति सा साध्य क्रिया। अत्र लिंग संख्यादीनाम् अन्वयो न भवति। यत्र लिंग संख्यादीनाम् अन्वयो भवति सा सिद्ध क्रिया। यथा पाकः कारकाणां क्रियायाम् अन्वयः इति नियमो अस्ति। एवं च कारकान्वय योग्यतावच्छेदिका साध्य क्रिया एव। अत्र सत्यः इत्यादौ तद्धित कृदादिभिः कारकान्वय योग्यतावच्छेदक साध्यत्वेन करणक्रियायाः बोधो न भवति। एवं च अश्वपदात् तृतीया विभक्तेः अथवा द्वितीया विभक्तेः प्रवृत्तिरेव नास्ति। साध्यत्वेन क्रियायाः उपस्थिताभावात् एव सत्यो अश्वः देवदत्तेन इति प्रयोग न भवति। अतः तद्धित परिगणनस्य किमपि फलं नास्ति। समास परिगणन विषये नागेशमतं विविच्यते। प्राप्तः आनन्दः यं पुरुषम् इति विग्रहे समासे प्राप्तानन्दः इति पदं निष्पन्नम्। यत्कर्मक प्राप्तिकर्ता आनन्दः इति विग्रह वाक्यार्थ ओदः। आनन्दकर्तृक प्राप्तिकर्म इति प्राप्तानन्दः इति समस्त पदस्य अर्थ। वृत्त्यर्थबोधकं वाक्यं विग्रह। अतः वृत्ति विग्रहयोः समानार्थकत्वं स्यात्, परन्तु विग्रहवाक्ये प्राप्तिपदं विशेषणम्, आनन्दपदं विशेष्यं, समासे आनन्दपदं विशेषणं, प्राप्तिपदं विशेष्यम्। अतः विशेष्य विशेषण व्यत्यासेन एकार्थी भावः कल्पनीयः स्यात्। एवं च वृत्ति विग्रहयोः समानार्थत्वभङ्गः स्यात्। किंच बहुव्रीहि समास विधानाय सामानाधिकरण्यम् अपेक्षितम् अस्ति। सामानाधिकरण्यस्य तात्पर्यं भवति विग्रहवाक्यस्य विशेष्यपदं समासेऽपि विशेष्यं स्यात्। प्राप्तानन्दः इत्यत्र तु समास विग्रहवाक्ययोः विशेष्यपदं समानं न भवति। अतः सामानाधिकरण्यभावात् अर्थात् समास विग्रहवाक्ययोः समान विशेष्यकबोधाभावात् बहुव्रीहि समासो न प्राप्नोति। एवं च प्राप्ता भार्यायं सः इति विग्रहे प्राप्तासु भार्यासु इति अलौकिक विग्रहे बहुव्रीहि समासे सुप्लुकि प्राप्ता भार्या इति अवस्थायां पूर्वोत्तरपदयोः एक विशेष्यक प्रतीतिजनकत्व रूपस्य सामानाधिकरण्यस्य अभावात्
स्त्रियाः पुंबत भाषित पुंस्कात् अनुं समानाधिकरणे इति सूत्रेण पुंबत भाव न प्राप्नोति तथा च प्राप्त भार्यः इति रूपं न सिद्ध्यति। अतः वृत्ति विग्रह वाक्ययोः समान विशेष्यकार्थबोधः आवश्यकः। अतएव कालाः परिमानिना इति सूत्रे भाष्ये प्राप्तः आनन्दः यं सः प्राप्तानन्दः उभयत्रापि प्राप्तिकर्त्रानन्दकर्म इति अर्थः स्वीकृतः। प्राप्तिकर्तृक आनन्दकर्म इत्यर्थबोधः असंगतः इति शंका उपस्थाप्यते। अत्र क्रियानिरूपितत्वं कर्मत्वं परन्तु कारकनिरूपितत्वं कर्मत्वं न संभवति। क्रियायाः कर्तरि कर्मणि च अन्वयो भवति परन्तु कारकाणां परस्परान्वयो न स्वीकृतः। अतएव आनंदकर्म इति असंगतं स्यात् इति शंका उदेति। नेक्स्ट अत्र समाधानम् उपस्थाप्यते। प्राप्तिकर्त्रानन्दकर्म इति वाक्ये प्राप्तेः विशेषणतया बोध भवति एवं आनन्दस्य विशेषतया बोधः। अत्र आनन्दनिरूपितकर्मत्वस्य बोधेपि तत्र विशेषणीभूता क्रिया प्राप्तिरूपा तन्निरूपितकर्मत्व ज्ञानं तत्र आरोप्यते। अतएव अत्र न दोषः। स्वर्गीध्वस्तः इति वत् इति शेखरे नागेशेन उक्तम्। तर्हि स्वर्गीध्वस्तः इति वाक्यस्य तात्पर्यं विवेच्यते। जीवस्य विनाशो नैव दृष्टः। यो जीवः स्वर्गे निवसति स स्वर्गी भवति। स्वर्गस्य अवधेः परिसमाप्तौ स्वर्गीध्वस्तः इति प्रयोगः भवति। क्षीणे पुण्ये मर्त्यलोकं विशन्ति इति वचनानुसारेण स्वर्गीरूपस्य जीवस्य पुनः अधःपतनं भवति। अत्र ध्वंसस्य प्रतियोगी स्वर्गी जीवो न भवति परन्तु तत् विशेषणीभूतः स्वर्गः ध्वंसस्य प्रतियोगी इति स्वीक्रियते। यद्यपि सावधबोधे स्वर्गी इत्यस्य विशेष्यतया भानं स्वीकृतं तथापि स्वर्गीध्वस्तः इति वाक्यात् स्वर्गः विनष्टः इति मानसिकबोध जायते। सत्यः इत्यत्र अनुद्भूतकर्मत्व शक्तिः प्रतिपाद्यते। अधुना ग्रामम् इति पदस्य उपदेशे यथा ग्रामनिष्ठ ओदनभूतकर्मत्व शक्तेः बोधो भवति तथैव तद्धितप्रत्ययेन कर्मत्वस्य उक्तत्वात् सत्यः इत्यादि पदे उद्भूतकर्मत्व शक्तेः बोध न भवति परन्तु कर्मत्व शक्तिः वर्तते। अतः सत्यः इत्यादौ अनुद्भूतकर्मत्व शक्तिः स्वीक्रियते। अत्र कर्मादेः क्रियाजनकत्वेन विभक्तिवाच्यतावच्छेदक उद्भूतशक्तिमत्वेन च न भानम्। अतः न विभक्ति प्रसक्तिः इति नागेशेन प्रतिपादितम्। कृदन्तस्य कर्मत्वस्य न क्रियायाम् अन्वयः इति विविच्यते। कृदन्ताः शब्दाः हि क्रियायोग्यता विशिष्टद्रव्यवाचिनो न तु उद्भूतां कारकशक्तिं प्रतिपादयन्ति इति कयटेन उक्तम्। अनेन तस्य कर्मत्वस्य क्रियायाम् अन्वयो न भवति इति प्रतीयते। कृत अभिहितो भावः द्रव्यवत् प्रकाशते इति भाष्यकारेण उक्तम्। लिंग संख्यान्वयित्वं द्रव्यत्वं यथा
ग्रामं गच्छति इत्यस्य स्थाने कर्म गच्छति प्रयोग न संभवति। ब्राह्मणाय देहि इत्यत्र संप्रदानाय देहि इति प्रयोगो न भवति। तथैव पक्वादि कृदंत पदैरपि विभक्ति प्रयोजक रूपेण कर्मादीनां प्रतितीर्न भवति। उद्भूत शक्तिमत्वाभावात् कर्मादि संज्ञा न प्राप्नोति। अतः अनविहिताधिकारो नावश्यकः। अत्रार्थे भाष्य प्रमाणं समुपस्थाप्यते। अनुद्भूत कर्मत्व शक्ति स्थले द्वितीया विभक्तेः विधानं न भवति। एवं च विभक्ति अप्राप्ति रूपार्थ अनुवादम एव अनविहिते इति सूत्रम न तु अपूर्व विधायकम सूत्रम। एतत्तु सुपः आत्मनः क्यच इति सूत्रे भाष्ये ध्वनितम्। देवदत्तः आत्मनः पुत्रम् इच्छति इति विग्रह वाक्यात् देवदत्त कर्तृक पुत्र कर्मक इच्छानुकूल व्यापारः इत्यर्थबोध भवति। देवदत्तः पुत्रीयति इति वाक्यात् अपि स एव अर्थः गम्यते। उभयत्रापि व्यापारस्य प्राधान्यम्। अतः क्यच प्रत्ययो विधीयते। परन्तु इष्टः पुत्रः इष्यते पुत्रः इत्यत्र फल विशेष्य रूपबोध भवति। अतः क्यच प्रत्ययो न भवति। यदा क्रियाफलस्य कर्मणः प्राधान्यं प्रतिपिपादयिषितं तदा वाक्यमेव प्रयुज्यते। पुत्रः इष्टः इत्यादि न तु क्यजन्तः तस्य अकर्मकत्वात् कर्मणि प्रत्यय अनुत्पादनात् इति कयटः आह। प्रायेण इत्यस्य यत् फलं दिखितेन उपस्थापितं तस्य प्रत्याख्यातं नागेशेन कृतं तदधुना विविच्यते। विषवृक्षोऽपि संवर्ध्य स्वयं छेतुमसाम्प्रतम् इति प्रायेण इत्यस्य फलं सिद्धान्तकौमुद्यां प्रतिपादितम्। अत्र संवर्धन क्रियायाः कर्म भवति विषवृक्षः। अत्र अपिना निपातेन अस्य कर्मत्वस्य उक्तत्वात् विषवृक्षः इत्यत्र प्रथमा भवति न तु कर्मणि द्वितीया। वस्तुतः नेदम् अनवहिताधिकारस्य प्रयोजनम् इति नागेशेन प्रतिपादितम्। अत्र अपि निपातेन अभिधानाभावेपि प्रथमा सिद्ध्यति। छेतुम् इत्यत्र तुमुन् प्रत्ययस्य साधुत्व विधानाय इष्यते इति क्रियायाः अध्याहारः कर्तव्यः। इष्यते इति क्रियायाः अध्याहारेण एव तुमुन् अणुबूलौ क्रियायां क्रियायाम् इति सूत्रस्य प्रवृत्तिर्भवति। तुमुन् प्रत्ययविधानाय सूत्रं भवति तुमुन् अणुबूलौ क्रियायाम्। अस्य सूत्रस्य प्रवृत्तिः कदा भवेत्? यदा इष्यते पदस्य अध्याहारस्य। अन्यथा क्रियार्था क्रिया उपपदत्वाभावात् तुमुन् प्रत्ययो न स्यात्। एवं च सकादि धातूनां योगाभावात् सकधृष इत्यादि सूत्रेणापि तुमुन् न भवेत्। इष्यते इति अध्याहारे तु इच्छार्थेषु तुमुन् इति तुमुन् प्रत्ययः सुलभः। विषवृक्षोऽपि संवर्ध्य स्वयं छेतुम् इष्यते इति यत् तद् असाम्प्रतम् अन्यायम् इति अर्थः। इष्यते इत्यत्र कर्मणि प्रत्ययः। अत्र तिङ् प्रत्ययेन कर्मत्व शक्तिः उक्ता भवति। तथा च संवर्धन क्रिया कर्मत्वम् अनुक्तम् अपि
उक्तवत् प्रतिभाति इति कर्मवाचकात् विषवृक्ष पदात् द्वितीया न भवति। क्रमादवं नारद इति अबोधिशः इत्यस्य साधुत्वं प्रदर्श्यते। क्रमातमं नारद इति अबोधिशः इति वाक्यं कर्तृवाच्ये वर्तते। अतः कर्मणः अनुक्तत्वात् नारद इत्यत्र अनुक्ते कर्मणि द्वितीया स्यात्, परन्तु माघेन कथं प्रथमा विभक्तेः प्रयोगः कृतः इति शंका आयाति। अत्र अपि न नारद इति श्रीकृष्णीय ज्ञानानुकरणं भवति। अतः अनुकरणस्य नारद इति प्रथमान्तपदस्य अप्रातिपदिकत्वात् द्वितीया विभक्तिः न भवति। अतएव तस्य साधुत्वम् अस्ति एव। निपातेन कर्मत्वशक्तेः अनुक्तत्वम् इति विषये विचारः उपस्थाप्यते। निपातेन कर्मत्वशक्तेः उक्ता न भवति। अतः अधिहरि इति प्रयोगः उपपद्यते। अधिहरि इति अव्ययीभाव समासे निपातेन अधिशब्देन अधिकरण रूपार्थस्य उक्तत्वेपि हरिशब्दात् सप्तमी भवति। अव्ययं विभक्ति समीप इत्यादीना सूत्रेण विभक्ति अर्थे विद्यमानं समर्थ सुबन्तं अव्ययेन साकं समस्यते। अत्र अधिनिपातेन अधिकरणत्वस्य उक्तत्वे हरिप्रातिपदिकात् ङि विभक्तिः नोत्पद्यते। हरिङि अधिषु इति विग्रहवाक्यं न संभवति, किंच शिवन्तत्वाभावात् समासो न प्राप्नोति। तथा च अव्ययं विभक्ति इति सूत्रे विभक्ति पद उपदेशो व्यर्थः स्यात्। विभक्ति पद उपदेश सामर्थ्यात् निपातेन विभक्त्यर्थस्य उक्तत्वेपि विभक्तिर्भवति इति कल्प्यते। वस्तुतः वचन सामर्थ्यात् इति कल्पना न करणीया। किंच निपातेन अभिधाने अपि प्रातिपदिकात् उद्भूत तत्शक्तिमत्त्वेन एव भानमिति न तत्र विभक्तिः सुलभा। अत्र सप्तम्यर्थस्य द्योतकः अधिनिपातः। इत्थं सूत्रस्य विचारः संपन्नः। अधुना पाठ्यांशः उपस्थाप्यते। पाठ्यस्य यः सारः निष्कर्षः संक्षेपेण उपस्थाप्यते। अभीते प्रथमा इति एकं वार्तिकम्। अभिधानं च प्रायेण तिङ्कृत्तदित समासेहि इति परिगणनं कृतं। तिङ्गः उदाहरणं हरिः सेव्यते। कृतः उदाहरणं लक्ष्म्या सेवितो हरिः। तदितस्य उदाहरणं सत्यः अश्वः। शतेन कृतः अश्वः। समासस्य उदाहरणं प्राप्तानन्दः। प्राप्तः आनन्दो यं स प्राप्तानन्दः। प्रायेण इत्यस्य फलं क्वचित् निपातेन अभिधानं। निपात अभिधानस्य उदाहरणं विषवृक्षोऽपि संवर्ध्य स्वयं छेतुम् असाम्प्रतं। परिगणनमिदं नागेशेन प्रत्याख्यातं। परिगणनस्य स्वीकारे कटं भीष्मं कुरु इति भीष्मत्वादि गुणविशिष्टस्य कटनिष्ठकर्मणः बोधनाय भीष्मपदात् द्वितीया। भीष्मरूपकर्मणः साक्षात् करणक्रियायाम् अन्वये भीष्मप्रातिपदिकात् द्वितीया। हरिः सेव्यते इति न परिगणनस्य फलम्, यतः अनवकाशा प्रथमा बाधिका भविष्यति। अनवकाशत्वात् परत्वात् वा प्रथमा इति प्रदर्श्य कृत परिगणनं प्रत्याख्यातं
सत्यः अश्वः इति तदित उदाहरणम् असंगतम्। औपगवः चित्रगुः इति प्रत्युदाहरणं स्वीकर्तव्यम्। भाष्यमते औपगवः चित्रगुः इति प्रत्युदाहरणं न युक्तम्। नागेशमते तद्धित परिगणनस्य समास परिगणनम् अपि नावश्यकम्।